नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे अद्य 73-शततमे सर्वेषां भवतां स्वागतम् अस्ति। विगते पाठे खनु अवधारणे इति धातुपर्यन्तं धातूनां रूपाणि निगदितानि गमहन जनखन इति सूत्रम् अपि व्याख्यातं। तद उदाहरणानि अपि प्रकटितानि। ततः अग्रे अद्य चीव्रि आदान संवरणयोः इत्यारभ्य धातूनां रूपाणि कथ्यन्ते। चीव्रि धातुः ऋदित् वर्तते। ऋदित्वस्य फलं चङ्परेणौ उपधायाः ह्रस्वनिषेधो भवति नागलोपिशाश्वृदिताम् इति सूत्रेण। उभयपदिनां धातूनां प्रकरणं प्रचलति। अतः चीव धातुः उभयपदी वर्तते। तस्मात् उभयोः अपि पदयोः रूपाणि उच्यन्ते। लटि चीवति चीवते, लिटि चिचीव चिचीवे, लुटि चीवितासि चीवितासे, लृटि चीविष्यति चीविष्यते, लोटि चीवतु चीवतां, लङि अचीवत अचीवत, विधिलिङि चीवेत चीवेत, आशीर्लिङि चीव्यात् चीविशिष्ट, लुङि अचीवीत अचीविष्ट, लृङि अचीविष्यत अचीविष्यत। चिचीव चिचीवे इति लिटि लकारे उभयोः पदयोः एकैकं रूपं प्रदत्तं ग्रन्थे। अग्रे वर्तते चायृणि पूजा निशामनयोः। पूजायां निशामने च, निशामनं ज्ञानं पूर्वम् अपि आगतो धातुः निशामने अर्थे। अयम् अपि ऋदित् वर्तते। चाय धातोः रूपाणि लटि चायति चायते। चाय शब्दः अपि संस्कृतः एव। हिंदी भाषायां यद् उच्यते चायं पिब, स चाय शब्दोऽपि चाय धातोः प्रयोगः। चायं पिब इत्येव संस्कृतभाषायां वक्तुं शक्यते धातूनाम् अनेकार्थत्वात्। तर्हि लटि रूपम् उक्तं चायति चायते, लिटि चचाय चचाये, लुटि चायितासि चायितासे, लृटि चायिष्यति चायिष्यते, लोटि चायतु चायतां, लङि अचायत अचायत, विधिलिङि चायेत चायेत, आशीर्लिङि चाय्यात् चायिशिष्ट, लुङि अचायीत अचायिष्ट, लृङि अचायिष्यत अचायिष्यत। अग्रे धातुरस्ति व्ययगतौ, गतौ अर्थे। वित्तस्य प्रवाहे अपि भवति। वित्तेन वस्तूनां क्रयणं भवति, तत्रापि वित्तस्य व्ययो भवति। तस्मात् व्यय धातोः रूपाणि वक्तव्यानि। लटि व्ययति व्ययते, लिटि वव्याय वव्यये, लुटि व्ययितासि व्ययितासे,
लिटि व्ययिष्यति व्ययिष्यते, लोटि व्ययतु व्ययताम, लङि अव्ययत अव्ययत, विधिलिंगी व्ययेत व्ययेत, आशीर्लिंगी व्यय्यात व्ययिशिष्ट, लुंगी अव्ययीत, उपधा वृद्धिर न, यान्तत्वात् हमयंत क्षणश्वश जागृणी स्वेदिताम इति वृद्धि निषेधः, अतो हलादिर्लघो इति प्राप्तस्य, अतः एकमेव रूपम अव्ययीत। आत्मनेपदे अव्ययिष्ट, लिंगी अव्ययिष्यत अव्ययिष्यत। अग्रे वर्तते दाश्री दाने, तालव्य सकारांतोयम, अग्रे दंत्य सकारांतोपि धातुः आगमिष्यति, सोपि दाने एव अर्थे वर्तते। अस्य धातोः रूपाणि लटि दाशति दाशते, लिटि ददाश ददाशे, लुटि दाशितासि दाशितासे, लिटि दाशिष्यति दाशिष्यते, लोटि दाशतु दाशताम, लङि अदाशत अदाशत, विधिलिंगी दाशेत दाशेत, आशीर्लिंगी दास्यात् दाशिशिष्ट, लुङि अदाशीत अदाशिष्ट, लिंगी अदाशिष्यत अदाशिष्यत। अत्रापि ददाश ददाशे, लिटि एकैकं रूपं द्वयोरपि पदयोः लिखितम्। अग्रे वर्तते भेश्री भये, भये अर्थे भेष धातु, मूर्धन्य शकारांतोयम, गतौ इत्येके केचन गतौ इत्यर्थे अपि धातुम इमं निगदन्ति। रूपाणि लटि भेषति भेषते, लिटि बिभेष बिभेषे, लुटि भेषितासि भेषितासे, लिटि भेषिष्यति भेषिष्यते, लोटि भेषतु भेषताम, लङि अभेषत अभेषत, विधिलिंगी भेषेत भेषेत, आशीर्लिंगी भेष्यात भेषिशिष्ट, लुङि अभेषीत अभेशिष्ट, लिङि अभेशिष्यत अभेशिष्यत। अग्रे द्वौ धातु वर्तेते भ्रेश्री भ्लेश्री, गतौ अर्थे, उभावपि हृदितौ स्तः। पूर्वं भ्रेष धातोः रूपाणि वक्तव्यानि। लटि भ्रेषति भ्रेषते, लिटि बिभ्रेष बिभ्रेषे, लुटि भ्रेषितासि भ्रेषितासे, लिटि भ्रेषिष्यति भ्रेषिष्यते, लोटि भ्रेषतु भ्रेषताम, लङि अभ्रेषत अभ्रेषत, विधिलिंगी भ्रेषेत भ्रेषेत, आशीर्लिंगी भ्रेष्यात भ्रेषिशिष्ट, लुङि अभ्रेषीत अभ्रेषिष्ट, लिङि अभ्रेषिष्यत अभ्रेषिष्यत। तथैव भ्लेश धातु, पूर्वं रेफः आसीत्, मध्ये अत्र लकारः अस्ति। भ्लेश धातोः रूपाणि लटि भ्लेषति भ्लेषते, लिटि बिभ्लेष बिभ्लेषे, लुटि भ्लेषितासि भ्लेषितासे, लिटि भ्लेषिष्यति भ्लेषिष्यते, लोटि भ्लेषतु भ्लेषताम, लङि अभ्लेषत अभ्लेषत, विधिलिंगी
भ्लेषेत भ्लेषेत, आशीर्लिंगी भ्लेष्यात् भ्लेषिशिष्ट, लुंगी अभ्लेषित अभ्लेषिष्ट, लिंगी अभ्लेषिष्यत् अभ्लेषिष्यत। अग्रे अस्ति अस गति दीप्त्या दानेषु, गतौ अर्थे दीप्तौ अर्थे आदाने च अर्थे अस धातुः अस्ति। अस भुवि अदादौ आगमिष्यति, तस्य अस्ति स्तः सन्ति इति रूपाणि भवन्ति। अयं बहुवादिकः शपविकरणः, अतः अस्य रूपाणि भवन्ति लटि असति असतः असन्ति, अससि असथः असथ, असामि असावः असामः। लिटि आस आसे, लुटि असितासि असितासे, लिटि अशिष्यति अशिष्यते, लोटि असतु असताम, लंगी आसत आसत, विधिलिंगी असेत असेत, आशीर्लिंगी अस्यात् अशिशिष्ट, लुंगी आसीत आशिष्ट, लिंगी आशिष्यत आशिष्यत। असति असते इति लटि रूपद्वयम् उक्तम्, आस आसे इति लिटि रूपद्वयम् उक्तम्। अयं शान्तोपि, उक्तः यः धातुः सः दन्त्यसकारान्तः, किंच मूर्धन्यषकारान्तोपि धातुरयं वर्तते, तस्यापि रूपाणि तथैव भविष्यन्ति। अशति अशते, आश आशे, अशिताशि अशिताशे, अशिष्यति अशिष्यते, अशतु अशताम, आशत आशत, अशेत अशेत, अश्यात् आशिशिष्ट अशिशिष्ट, लुंगी आशीत आशि आशिष्ट, लिंगी आशिष्यत आशिष्यत। अग्रे धातुरस्ति स्पर्श, बाधन स्पर्शनयोः, बाधने अर्थे स्पर्शने च अर्थे। अत्र स्पर्शनम स्पर्शः नास्ति, अपितु वस्तुतः स्पर्शनम इति अर्थपाठे भवेत्, बाधन स्पर्शनयोः। स्पर्शनम किं? स्पर्शनम ग्रथनम, ग्रथनम ग्रंथे अर्थे वर्तते अयं धातुः, ग्रथने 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 न ग्रंथो भवति, ग्रंथः ग्रथ्यते, यः ग्रथ्यते स ग्रंथः। अस्मादेव धातोः पस्पशा शब्दः सिद्ध्यति। महाभाष्यस्य प्रथमम् आहन्निकं पस्पशाहन्निकं, पस्पशां विना व्याकरणं न शोभते। अनुत्सूत्र पदन्यासा सद्वृत्ति सन्निबंधन शब्द विद्येव नो भाति राजनीति रपस्पशा, यथा अपस्पशा शब्द विद्या न भाति, पस्पशां विना शब्द विद्यायाः व्याकरणस्य शोभा नास्ति, तथैव राजनीतिरपि पस्पशां विना न शोभते। तर्हि अस्य धातोः रूपाणि लटि स्पशति स्पशते, लिटि शर्पूर्वाः खयः इत्यनेन सकारस्य लोपो भवति, खयः पकारस्य शेषो भवति, अतः रूपाणि भवन्ति लिटि
पश्पाश पश्पशतु पश्पशु पश्पशिथ पश्पशथु पश्पश पश्पाश पश्पश पश्पशिव पश्पशिम आत्मनेपदे पश्पशे पश्पशाते पश्पशिरे पश्पशिषे पश्पशाते पश्पशिध्वे पश्पशे पश्पशिवये पश्पशिमये लुटी स्पशितासि स्पशितासे लिटि स्पशिष्यति स्पशिष्यते लोटी स्पशतु स्पशताम लंगी अस्पशत अस्पशत विधिलिंगी स्पशेत स्पशेत आशीर्लिंगी स्पश्यात स्पशिशिष्ट लुंगी अस्पशीत अस्पाशीत अत्र अतो हलादिर्लघो इति वृद्धि विकल्पेन भवति रूपद्वयम् आत्मनेपदे अस्पशिष्ट लृङि अस्पशिष्यत अस्पशिष्यत अस्मात् धातोः पश्पशा कथं सिद्ध्यति जानन्ति धातुः स्पश अस्ति तस्मात् पश्पशा इति रूपं कथं स्पश धातोः यङ् प्रत्ययो भवति क्रियासमभिहारे धातोरेकाचो हलादे क्रियासमभिहारे यङ् क्रियासमभिहारः पौनः पुण्यं भृशार्थश्च स्पश धातोः यङि प्रत्यये पस्पश्य इति धातुर्भवति तस्मात् यङन्तात् पस्पश्य इति धातोः अचि प्रत्यये कृति पचादिभ्योज भवति अचि पचादित्वात् अचि प्रत्यये तस्मिन् परतः यङोचि च इति अचि परे यङो लुक् भवति यङो लुकि कृते पस्पश अ सम्मिलने पश्पशा स्त्रीत्व विवक्षायां टापि पश्पशा इति रूपं सिद्ध्यति अग्रे लश कान्तौ मूर्धन्यान्तो वर्तते कान्तौ वर्ते लश धातुः अस्ति कान्तिः इच्छा कमुकान्तौ इत्यत्र आगतः वा भ्राशेति श्यन् वा पूर्वं सूत्रम् आगतं वा भ्राश भ्लाश भ्रमुक् क्रमुक् क्लमुत्रसि त्रुटि लशः एभ्यः धातुभ्यः शपं बाधित्वा विकल्पेन श्यन् प्रत्ययो भवति पक्षे शप अपि भवति लश धातुः अस्ति तत्र सूत्रे पठितः तस्मात् लश धातोः सार्वधातुकेषु लकारेषु नित्यं प्राप्तं शपं बाधित्वा वा भ्राशभ्लाशेति सूत्रेण विकल्पेन पाक्षिकः शन् प्रत्ययो भवति अतः सार्वधातुकेषु लकारेषु शन् विकरण विशिष्टम एक विधम रूपम पक्षे शप विकरण विशिष्टम द्वितीयं रूपम एवं च द्विविधं रूपं भवति यथा लटि लश्यति लशति लश्यते लशते चत्वारि रूपाणि जातानि एवमेव सर्वेषु सार्वधातुकेषु लकारेषु चत्वारि रूपाणि भविष्यन्ति शन् पक्षे रूपद्वयं परस्मैपदे अपि आत्मनेपदे अपि तथैव शप पक्षे रूपद्वयं परस्मैपदे आत्मनेपदे लिटि लकारे ललाश लेशतुः लेशुः आत्मनेपदे लेशे लेशाते लेशिरे लुटि लशितासि लशितासे लिटि लशिष्यति लशिष्यते लोटि लश्यतु लसतु लश्यतां लशतां लङि अलश्यत अलशत अलश्यत अलशत विधिलिङि लश्येत लशेत लशेत लश्येत
आशीर्लिंगी लश्यात् लशिशिष्ट लुङि अलशीत अलाशीत रूपद्वयम् वृद्धि विकल्पेन अलशिष्ट लृङि अलशिष्यत अलशिष्यत चष भक्षणे भक्षणे अर्थे चष धातुः अस्ति रूपाणि लटि चषति चषते लिटि चचाश चेषतुः चेषुः आत्मनेपदे चेषे चेषाते चेषिरे लुटि चषिताशि चषितासे लृटि चषिष्यति चषिष्यते लोटि चषतु चषताम लङि अचषत अचषत विधिलिंगि चषेत चषेत आशीर्लिंगि चष्यात् चषिशिष्ट लुङि अचाशीत अचशीत अचशिष्ट लृङि अचशिष्यत अचशिष्यत ततः छष हिंसायां तत्र चकारः आसीत् अत्र छकारः वर्तते अर्थभेदो जातः अस्य धातोः हिंसा अर्थः भक्षणेपि हिंसा भवत्येव हिंसां विना भक्षणं भवति नहीं भवति हरितानि जीवितानि यानि वस्तूनि भवन्ति शाकादीनि तानि अपि भक्ष्यन्ते तत्र तत्र हिंसा वर्तते एव भक्षेरहिंसार्थस्य न इति वार्तिकं पठितं कारकप्रकरणे गतिबुद्धि इति सूत्रवार्तिके भक्षयति बलिवर्धान् सस्यं तत्र हिंसा वर्तते वनस्पतयः जीवन्ति श्वसन्ति प्राणान् धारयन्ति अतएव वर्धन्ते अतएव पुष्प्यन्ते अतएव फलन्ति इति कश्चन नवीनः आविष्कारो नास्ति यथा अद्यतन वैज्ञानिकैः प्रकटितं भारतवर्षस्य बोस् महाभागेन वैज्ञानिकस्य नाम स्मर्यते बसु आसीत् कश्चन वैज्ञानिकः तेन अयम् आविष्कारः कृतः यत् ये वनस्पतयः सन्ति तेपि प्राणिनः सन्ति तेपि जीवन्ति अयं कश्चन नवीनः आविष्कारः नास्ति अस्माकं तु सिद्धान्तकौमुद्याः ग्रन्थे वार्तिकस्य उदाहरणे एव लिखितम् अस्ति भक्षयति बलिवर्धान् सस्यं तत्र हिंसा वर्तते निषेधः कुत्र अस्ति अहिंसार्थस्य भक्षेः भक्षेरहिंसार्थस्य न अत्र तु हिंसा वर्तते सस्य भक्षणे क्षेत्रे यानि सस्यानि हरितानि भवन्ति तानि जीवन्ति अतः पशवः तान् भक्षयन्ति चेत् तानि सस्यानि भक्षयन्ति चेत् तत्र भक्षणे हिंसा भवति छष हिंसायां रूपाणि छषति छषते लिटि चच्छाष चच्छषतुः चच्छषुः आत्मनेपदे चच्छषे चच्छषाते चच्छषिरे लुटि छषिताशि छषितासे लृटि छषिष्यति छषिष्यते लोटि छषतु छषतां लङि अच्छषत अच्छषत विधिलिङि छषेत छषेत आशीर्लिङि छष्यात् छषिशिष्ट लुङि अच्छाशीत अच्छशीत अच्छशिष्ट लृङि अच्छशिष्यत अच्छशिष्यत अग्रे अस्ति झष आदान संवरणयोः आदाने संवरणे च अर्थे पूर्वम् अपि धातुः आगतः आदान संवरणयोः अर्थे अस्य रूपाणि झषति झषते
जझास जझसतु जझसु, जझसे जझसाते जझसिरे, झसितासि झसितासे, झशिष्यति झशिष्यते, झसतु झसताम, अझसत अझसत, झसेत झसेत, झस्यात् झसिशिष्ट, अझसित अझासित, अझस शिष्ट, अझशिष्यत अझशिष्यत। भवतु अत्रैव पाठ विरामार्थं निर्दिश्यते। अत्रैव भवतु पाठ विरामः। ओम शांति शांति शांति।